श्रीमद्भागवतम् 7வது स्कन्दम् 9வது अध्यायम्। अथ नवमोऽध्यायः। नारद उवाच एवं सुरादयः सर्वे ब्रह्मरुद्रपुरःसराः नोपैतुमशकन्मन्यो संरम्भं सुदुरासदम्। साक्षात् श्रीप्रेषिता देवैर्दृष्ट्वा तन्महदद्भुतम् अदृष्टाश्रुतपूर्वत्वात् सा नोपेयाय शङ्किता। प्रह्लादं प्रेषयामास ब्रह्मावस्थितमन्तिके तात प्रश्मयोपेहि स्वपित्रे कुपितं प्रभुम्। ततेति शनकैराजन् महाभागवतोर्बकः उपेत्य भुवि कायेन ननाम विद्रुताञ्जलिः। स्वपादमूले पतितं तमर्बकं विलोक्य देव कृपया परिप्लुतः उत्थाप्य तच्छीर्ष्णी यततात् कराम्बुजं कालाहि वित्रस्तिधियां कृता भयम्। स तत्करस्पर्शधूता किलाशुभः सपथ्यभिव्यक्तपरात्मदर्शनः। तत्तत्पादपद्मं हृदि निर्वृतो ददौ कृष्यत्तनुक्लिन्नहृदश्रुलोचनः। आस्तोषेद्धरिमेकाग्र मनसा शुसमाहितः प्रेमगद्गतया वाचा तन्यस्तहृदये क्षणः। प्रह्लाद उवाच ब्रह्मादयसुरगणा मुनयोऽथ सिद्धाः सत्त्वैकतानमतयो वचसां प्रवाहैः नाराधितुं पुरुगुणैरधुनापि पिप्रुः किं तोष्टुमर्हति स मे हरिरुग्रजातेः। मन्ये धनाभिजनरूपतपश्रुतौजस् तेजप्रभावबलपौरुषबुद्धियोगाः नारदनाय हि भवन्ति परस्य पुंसो भक्त्या तुतोष भगवान् गजयोतपाय। विप्राद्विषद्गुणयुद्धाधरविन्दनाभ पादारविन्दविमुखाश्वपचं वरिष्ठम् मन्ये तदर्पितमनोवचने हितार्थ प्राणं पुनाति स कुलं न तु भूरिमानः। नैवात्मनः प्रभुरयं निजलाभपूर्णो मानं जनात विदुषः करुणो वृणीते। यद्यज्ञनो भगवते विदधीतमानं तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः। तस्मादहं विगतविक्लव ईश्वरस्य सर्वात्मना महि गृह्णामि यथा मनीषम्। नीचो जया गुणविसर्गमनुप्रविष्टः पूयेत येन हि पुमान् अनुवर्णितेन। सर्वे ह्यमि विधिकरास्तव सत्त्वमाधाम्नो ब्रह्मादयो वयमेव न चोद्विजन्तः। क्षेमाय भूतय उतात्मसुखाय चास्य विक्रीडितं भगवतो रुचिरावतारैः। तद्यच्च मन्युम् असुरस्य हतस्त्वयाद्य मोदेत साधुरपि वृश्चिकसर्पहत्या। लोकाशनिर्वृतिमिताः प्रतीयन्ति सर्वे रूपं नृसिंहविभयाय जना स्मरन्ति। नाहं बिभें यजिततेति भयानकास्य जिह्वार्घनेन्द्रभ्रुकुटिरभसोग्रदंष्ट्रात् आन्ध्रस्रजक्षदजकेसरसङ्गुकर्णान्
निर्घ्रादभीतदिगिभादरिभिन्नकाग्रात् त्रस्तोऽस्म्यहं कृपणवत्सलदुःसहोग्र संसारचक्रगदनाग्रसतां प्रणीतः बद्धस्वकर्मभिरुश्शतमदेङ्घ्रिमूलं प्रीतोपवर्गशरणं ह्यवसेकदानो यस्मात् प्रिया प्रियवियोगसयोगजन्म शोकाग्निना सकलयोनिषु दह्यमानः दुःखौषधं तदपि दुःखमदन्त्याहं भूमन् भ्रमामि वद मे तव दास्य योगम् सोऽहं प्रियस्य सुहृदपरदेवताया लीलाकथास्तव नृसिंहविरुञ्च गीताः अञ्जस्ति धर्म्यनुगृणन् गुणविप्रमुक्तो दुर्गाणि ते पदयुगालय हंससङ्गः बालस्य नेहशरणं पितरो नृसिंह नार्तस्य चागदमुदन्वति मज्जतो नौ तप्तस्य तत्प्रतिविधीर्य इजान्यचेष्ट स्थावद्विबोधनपृतां त्वदुपेक्षितानां यस्मिन् यतो यर्हि येन च यस्य यस्माद् यस्मै यथा यदुत यस्त्वपरः वा भावकरोति विकरोति पृथक् स्वभावः सञ्ज्योतितस्ततखिलं भवतः स्वरूपम् मायामनसृजति कर्ममयं बलीयः कालेन चोदितगुणानुमतेन पुंसः छन्दोमयं यदजयार्पितषोडशारं संसारचक्रमजकोतिधरे त्वधन्यः स त्वं हि नित्यविजिदात्मगुणस्वधाम्ना कालो वसीकृतविसृज्य विसर्गशक्तिः चक्रे विसृष्टम् अजयेश्वर षोडशारे निष्पीड्यमानम् उपकर्ष विभो प्रपन्नम् दृष्टा मया दिवि विभो अखिलदिष्ण्यपानाम् आयुश्रियो विभव इच्छति याज्ञनोऽयम् ये अस्मत्पितुः कुपितहास विजृम्भितभ्रू विस्फूर्जितेन लुलिता स तु ते निरस्तः तस्मादमुस्तनुभृत महामाशिषोऽज्ञ आयुश्रियं विभवमैन्द्रियमाविरिञ्चात् नेच्छामि ते विलुलितानोरुविक्रमेण कालात्मनोपनय मां निजभृत्य पार्श्वम् कुत्राशिषश्रुतिसुखां मृगतृष्णिरूपाः क्वेदं कलेवरम् अशेषरुजां विरोहः निर्विद्यते न तु जनो यदपीति विद्वान् कामानलं मधुलवै शमयन् दुरापैः क्वाहं रजप्रभव ईश तमोदिकेऽस्मिन् जातः सुरेतरकुले क्व तवानुकम्पा न ब्रह्मणो न तु भवस्य न वैरमाया यन्मेर्पितशिरसि पद्मकरप्रसादः नैषा परावरमतिर्भवतो ननुष्याज जन्तोर्यथा आत्मसुहृदो जक्तस्तदापि संसेवया सुरतरोरिव ते प्रसादः सेवानुरूपमुदयो न परावरत्वम् एवं जनं निपतितं प्रभवाहि कूपे कामाभिकाममनुय प्रपतन् प्रसङ्गात् कृत्वा आत्मसा सुरर्षिणा भगवन् गृहीतः सोऽहं कथं नु विसृजे तव भृत्य सेवाम् मत्प्राणारक्षणम् अनन्तपितुर्वदस्य मन्ये स्वभृत्य ऋषिवाक्यं मृतं विधातुम् खड्गं प्रगृह्य यदवोचद सद्विदित्सु स्वामीश्वरो मदपरोऽवतु कं हरामि
एकस्त्वमेव जगदेतदमुष्य यद्वम् आद्यन्तयो पृथगवस्यसि मध्यतश्च सृष्ट्वा गुणव्यतिकरं निजमाययेदं नानेव तैरवसितस्तदनुप्रविष्टः त्वं वा इदं सदशदीश भवांस्ततोऽन्यो मायायतात्मपरबुद्धिरियं ह्यपार्था यद्यस्य जन्मनिधनं स्थितिरीक्षणं च तद्वै तदेव वसुकालवदष्टितर्वोः यस्येदमात्मनि जगद्विलयाम्बुमध्ये शेषे आत्मना निजसुखानुभवो निरीहः योगेन मीलितदृगात्मनीपितनिद्रः तुर्यो स्थितो न तु तमो न गुणांशयुङ्क्षे तस्यैव ते विपुरिदं निजकालशक्त्या संशोधितप्रकृतिर्धर्मन आत्मकूढम् अम्बस्य नन्दशयनाद् विरमत्समाधेर्नाभेरभूत्स्वकणिकावडवन् महाब्जम् तत्सम्भवः कविरधोऽन्यदपश्यमानस्त्वां बीजम् आत्मनि तदं स्वबहिर्विचिन्त्य नाविन्दधप्तशतमप्सु निमज्जमानो जातेऽङ्कुरे कथमोहोपलभेत बीजम् स त्वात्मयोनिरतिविस्मित आस्थितोऽब्जं कालेन तीव्रतपसा परिशुद्धभावः त्वाम् आत्मनीश भुवि गन्धमिवादिसूक्ष्मं भूतेन्द्रियशयमेय विततं ददर्श एवं सहस्रवदनाङ्घ्रिशिरःकरोरु नासास्य कर्णनयनाभरणायुधाढ्यम् मायामयं सदुपलक्षितसन्निवेशं दृष्ट्वा महापुरुषमापमोदं विरिञ्चः तस्मै भवान् हयशिरस्तनुवं च बिभ्रत् वेदद्रुहावतिबलो मधुकैटभाग्यो हत्वा अनयच्छ्रुतिगणांस्तु रजस्तमश्च सत्वं तव प्रियतमां तनुमामनन्ति एतं ऋतुर्यगृषिदेव जशावधारैर्लोकान् विभावयसि हंसि जगत्प्रतिपान् धर्मं महापुरुषपासुयुगानुवृत्तं चण्डकलो यदभवस्त्रियुगोदसत्वम् नैतन्मनस्तव कथासु विघण्टनाथ सम्प्रीयते दुरितदुष्टमसाधुतीव्रम् कामातुरं हर्षशोकभयैषणार्थं तस्मिन् कथं तव गतिं विमृशामि दीनः जिह्वे कथोऽच्युतविकर्षति मा वितृप्ता शिष्णो अन्यतस्त्वगुतरं श्रवणं कुतश्चेत् घ्राणोऽन्यतः शबलदृक्व च कर्मशक्तिर्बह्व्यसपत्न्य इव गेहपतिं लुनन्ति एवं स्वकर्मपतितं भववैतरण्याम् अन्योन्यजन्ममरणाशनभीतभीतम् पश्यज्जनं स्वपरविग्रहवैरमैत्रं हन्तेति पारचरपिपृहि मूढमध्य कोऽन्वत्र ते किल गुरो भगवन् प्रयास उत्तारणेस्य भवसम्भवलोपहेतोः मूढेषु वै महदनुग्रह आर्तबन्धो किं तेन ते प्रियजनान् अनुसेवतां नः नैवोद्विजे परधुरत्ययवैतरण्याः त्वद्वीर्यगायनमहामृतमग्नचित्तः सोचे ततो विमुखचेतसेन्द्रियार्थ मायासुखाय परमुद्वहतो विमूढान् प्रायेण देवमुनयः स्वविमुक्तिकामा मौनं चरन्ति विजनेन परार्थनिष्ठाः नैतान् विहाय कृपणान् विमुमुक्षये को नान्यं त्वदस्य शरणं भ्रमतोऽनुपश्ये
यैन्मेतुनादिगृहमेदि सुखं हि तुच्छं कण्डूयनेन करयोरिव दुःखदुःखम् तृप्यन्ति नेककृपणा बहुदुःखभाजः कण्डूतिवन्मनसिजं विषहेतधीरः मौनव्रतश्रुतथबोध्ययनः स्वधर्म व्याख्यारहो जपसामादय आपवर्ग्याः प्रायः परं पुरुषते द्विजेन्द्रियाणां वार्ता भवन्त्युत न वात्रतुधाम्बिकानाम् रूपे इमे सदसति तव वेदसृष्टे बीजाङ्कुराविव न चान्यदरूपकस्य युक्ता समक्षम् उभयत्र विचिन्वते त्वां योगेन वह्निमिव दारुषु नान्यतः स्यात् त्वं वायुरग्निरवनिर्वियदम्बुमात्राः प्राणेन्द्रियाणि हृदयं चिदनुग्रहश्च सर्वं त्वमेव सगुणो विगुणश्च भूमन् नान्यत्वदष्ट्यपि मनोवचसा निरुक्तम् नैते गुणानगुणिनो महदादयो ये सर्वे मनःप्रभृदय सहदेवमर्त्याः आद्यन्तवन्त उर्गाय विदन्ति हि त्वाम् एवं विमृशसुधियो विरमन्ति शब्दात् ततेर्हत्तमनमस्तुति कर्मपूजाः कर्मस्मृतिशरणयो श्रवणं कथायां संसेवया त्वयि विनेति षडङ्गया किं भक्तिं जनपरमहंसगतौ लभेत नारद उवाच एतावद्वर्णितगुणो भक्त्या भक्तेन निर्गुणः प्रह्लादं प्रणतं प्रीतो यतमन्युरभाषत श्रीभगवानुवाच प्रह्लाद भद्रभद्रं ते प्रीतोऽहं ते असुरोत्तम वरं वृणीष्वाभिमतं कामपूरोऽस्म्यहं नृणाम् माम प्रीणत आयुष्मन् दर्शनं दुर्लभं हि मे दृष्ट्वा मां न पुनर्जन्तुरात्मानं धप्तुमर्हति प्रीणन्ति ह्यत मां धीराः सर्वभावेन साधवः श्रेयस्कामा महाभागाः सर्वासामशिषां पतिम् एवं प्रलोभ्यमानोऽपि वरैलोकप्रलोभनैः एकान्ते द्वाद्भगवती नैचत्तानसुरोत्तमः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादचरिते भगवत्स्तवो नाम नवमोऽध्यायः। श्रीहर्ये नमः। श्रीहर्ये नमः। श्रीहर्ये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। सद्गुरुनाथ महाराज की जय।